सुब्रह्मण्य षडक्षराष्टोत्तरशतनामस्तोत्रम् शरण्यः सर्वतनयः सर्वाणि प्रियनन्दनः सरकाननसम्भूतः सर्वरीसमुखसमः शङ्करः शरणत्राता शशाङ्कमुकुटोज्ज्वलः सर्मदः शङ्खकण्ठश्च सरकात्मकहेतिभृत् शक्तिधारी शक्तिकरः शतकोट्यर्कपाटलः समदः शतरुद्रस्तः शतमन्मथविग्रहः रणग्रणी रक्षणकृद्रक्षोबलविमर्दनः रहस्यज्ञो रतिकरो रक्तचन्दनलेपनः रत्नधारी रत्नभूषो रत्नकुण्डलमण्डितः रक्ताम्बरो रम्यमुखो रविचन्द्राग्निलोचनः रमाकलत्रजामाता रहस्यो रघुपूजितः रसकोणान्तरालस्थो रजोमूर्तिरतिप्रदः वसुधो वटुरूपश्च वसन्तऋतुपूजितः वलवैरीसुतानाथो वनजाक्षो वराकृतिः वक्रतुण्डानुजो वत्सो वरदाभयहस्तकः वत्सलो वर्षकारश्च वसिष्ठाद्रिप्रपूजितः वनिग्रूपो वरेण्यश्च वर्णाश्रमविधायकः वरदो वज्रभृद्वन्द्यो वन्दारो जनवत्सलः नकाररूपो नलिनो नकारयुतविमन्त्रकः नकारवदननिलयो नन्दनो नन्दिवन्दितः नटेशपुत्रो नम्रभूर्नक्षत्रग्रहनायकः नगग्रनिलयो नम्यो नमोद्भक्तफलप्रदः नवनागो नगहर नवग्रहसुगन्धितः नववीराग्रजो नव्यो नमस्कारस्तुतिप्रियः भद्रप्रदश्च भगवान् भवारण्यधवानलः भवोद्भवो भद्रमूर्ति भद्रतासुरमण्डलः भयापहो भर्गरूपो भक्ताभीष्टफलप्रदः भक्तिगम्यो भक्तनिधिर्भयक्लेशविमोचनः भरतागम सुप्रीतो भक्तो भक्तार्तिभञ्जनः भयकृद्भरताराध्यो भरद्वाजऋषिस्तुतः वरुणो वरुणाराध्यो वलारातिमुखस्तुतः वज्रशक्त्यायुधोपेतो वरो वक्षस्थलोज्ज्वलः वस्तुरूपो वसिध्ययो वलित्रयविराजितः वक्रालको वलयधृत् वलत्पीताम्बरोज्ज्वलः वचो रूपो वचनदो वचो अतीतचरित्रकः वरदो वस्यफलदो वल्लीदेवी मनोहरः इति षडक्षराष्टोत्तरशतनामस्तोत्रम्।